मोक्षपरायणः विगते च भयक्रोधो यस्या मुक्त एव सा युक्ताहारविहारस्य युक्तचेतस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः दैवी एषा गुणमयी भवनाया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतान्तरन्ति ते अग्निज्योतिरः शुक्लः षण्मासानुत्तरायणम् यत्र पयासा गच्छन्ति तान्यब्रह्माविदो जनः यो मामाजनादिं च वेति लोकामहेश्वरम् अभिषेकसुराचारो देशे नान्यभाक् शास्त्रेव सन्तव्या सत्यव्यावसितो दिशः यो मामाजनादिं च वेति लोकामहेश्वरम् अतमूढसमर्थेषु अर्धभागैकमुच्यते।